श्रीबगलामुखी हृदयम्। ओम अस्य श्रीबगलामुखी हृदयमाला मंत्रस्य नारद ऋषिः अनुष्टुप् छन्दः। श्रीबगलामुखी देवता ह्रीं बीजं क्लीं शक्तिः ऐं कीलकं श्रीबगलामुखी प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ न्यासः ओम नारद ऋषये नमः शिरसि, ओम अनुष्टुप् छन्दसे नमः मुखे, श्रीबगलामुखी देवतायै नमः हृदये, ओम ह्रीं बीजाय नमः गृहे, ओम क्लीं शक्तये नमः पादयोः, ओम ऐं कीलकाय नमः सर्वाङ्गे। करन्यासः ओम ह्रीं अंगुष्ठाभ्यां नमः, ओम क्लीं तर्जनीभ्यां नमः, ओम ऐं मध्यमाभ्यां नमः, ओम ह्रीं अनामिकाभ्यां नमः, ओम क्लीं कनिष्ठिकाभ्यां नमः, ओम ऐं करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः ओम ह्रीं हृदयाय नमः, ओम क्लीं शिरसे स्वाहा, ओम ऐं शिखायै वषट्, ओम ह्रीं कवचाय हुम्, ओम क्लीं नेत्रत्रयाय वषट्, ओम ऐं अस्राय फट्, ओम ह्रीं क्लीं ऐं भूर्भुवस्वरोमेति दिग्बन्धः। ध्यानं पीताम्बरां पीतमल्यां पीताभरणभूषितां पीतकञ्चपदद्वन्द्वां बगलां चिन्तये निशम् इति ध्यात्वा पञ्चमुद्रया सम्पूज्य पीतशङ्खगदाहस्ते पीतचन्दनचर्चिते बगले मे वरं देहि शत्रुसङ्गविधारिणी। सम्प्राप्य ओम ह्रीं क्लीं ऐं बगलामुखे गदाधारिण्ये प्रेतासनाद्यासिन्यै स्वाहा इति मन्त्रं जपित्वा पुनः पूर्ववृद्धध्यायादि षण्खङ्गन्यासं कृत्वा स्तोत्रं पठेत्। करन्यासः ओम ह्रीं अंगुष्ठाभ्यां नमः, ओम क्लीं तर्जनीभ्यां नमः, ओम ऐं मध्यमाभ्यां नमः, ओम ह्रीं अनामिकाभ्यां नमः, ओम क्लीं कनिष्ठिकाभ्यां नमः, ओम ऐं करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः ओम ह्रीं हृदयाय नमः, ओम क्लीं शिरसे स्वाहा, ओम ऐं शिखायै वषट्, ओम ह्रीं कवचाय हुम्, ओम क्लीं नेत्रत्रयाय वषट्, ओम ऐं अस्राय फट्, ओम ह्रीं क्लीं ऐं भूर्भुवस्वरोमेति दिग्वोमकः दिग्विमोकः। वन्देऽहं बगलां देवी पीतभूषणभूषितां तेजोरूपमयीं देवी पीततेजस्वरूपिणीं गदाभ्रमणा भिन्नाभ्रां भ्रुकुटिभीषणाननां भीषयन्तीं भीमशत्रून् भजे भक्तस्य भव्यदां पूर्णचन्द्रसमानास्यां पीतगन्धानुलेपनां पीताम्बरपरिधानां पवित्रामाश्रयाम्यहं पालयन्ती मनुपलं प्रसमीक्षावनीतले पीताचाररतां भक्तां तां भवानी भजाम्यहं पीतपद्मपदद्वन्द्वां चम्पकारण्यवासिनीं पीतावतंसां परमां वन्दे जववन्दितां लसच्चारु सिञ्चा समुज्जीरपादां चलस्वर्णकर्णावतं साञ्जितास्यां वलत्पीतचन्द्राननां चन्द्रवन्दां भजे पद्मजाडीज्यसम्पादपद्मां सुपीताभयामालया पूतमन्त्रं परन्ते जपन्तो जयं सल्लभन्ते रणे रागरोषाप्लुतानां रिपूणां विवादे बलाद्वैरक्रुद्धातमातः भरत्पीतभास्वत्प्रभा हस्काराभां गदा गञ्जितामित्रगर्वां गरिष्ठां गरियो गुणागारगात्रां गुणाढ्यां गणेशादिगम्यां श्रये निर्गुणाढ्यां जनाये जपन्त्युग्रबीजं जगत्सु परं प्रत्यहं ते स्मरन्तः स्वरूपं भवेद्वादिना वाग्मुखस्तम्भ आद्ये जयो जायते जल्पतामाशु तेषां तव ध्याननिष्ठा प्रतिष्ठात्मप्रज्ञा वतां पादपद्मार्चने प्रेमयुक्ताः प्रसन्ना नृपाः प्राकृताः पण्डिता वा पुराणादिगाधा सुतुल्या भवन्ति। नमामस्ते मातः कनककमनीयाङ्घ्रिजलजं बलद्विद्युद्वर्णां गणतिमिरविध्वंसकरणं भवाद्धौ मग्रात्मोत्तरणकरणं सर्वशरणं प्रपन्नानां मातर्जगति बगले दुःखदमनं ज्वलज्योत्स्रारत्नाकर रमणि विषक्ताङ्गभवनं स्मरामस्ते धाम स्मर हर हरीन्द्रेन्द्रप्रमुखैः अहोरात्रं प्रातः प्रणयनमनीयं सुविशदं परं पीताकरं परिचितमणिद्वीपवसनं वदामस्ते मातः श्रुतिसुखकरं नाम ललितं लसन्मात्रावर्णं जगति बगलेति प्रचरितं जलन्तिष्ठन्तो वयमुपविशन्तोऽपि शयने भजामो यच्छेयो दिवि दुरवलभ्यं दिविशदां
पदार्थायां प्रीतिः प्रतिदिनमपूर्वा प्रभवतु यथा ते प्रासन्नं प्रतिफलमपेक्षं प्रणमताम् अनल्पं तन्मातर्भवति भृतभक्त्या भवतु नो दिशातः सद्भक्ति भुवि भगवतां भूरि भवदां मम सकलरिपूणां वाग्मुखे स्तम्भयाशु भगवति रिपुजिह्नां कीलय प्रस्थतुल्यां व्यवसितकलबुद्धिं नाशयाशु प्रगल्भां मम कुरु बहुकार्यं सत्कृपेम्ब प्रसीद व्रजतु मम रिपूणां सद्मनि प्रेतसंस्था करधृतगदया तान् दातयित्वा शुरोषात् सदनवसनध्यायं सद्म तेषां प्रदह्य पुनरपि बगला स्वस्थानमायातु शीघ्रं करधृतरिपुजिह्नापीडनव्यग्रहस्तां पुनरपि गदया तां स्थाडयन्तीं सुतन्त्रां प्रणतसुरगणानां पालिकां पीतवस्त्रां बहुदलबगलां तां पीतवस्त्रां नमामः हृदयवचनकायैः कुर्वतां भक्तिपुञ्जं प्रकटितकरुणार्द्रां प्रीणते जल्पतीति धनमत बहुधान्यं पुत्रपौत्रादिवृद्धिः सकलमपि किमेभ्यो देयमेयं त्ववश्यं तव चरणसरोजं सर्वदा सेव्यमानं द्रुहिणहरिहराद्यैर्देववृन्दैः शरण्यं मृदुलपि शरणं ते शर्मदं सूरिसेव्यं वयमिह करवामो मातरे तद्विधेयं बगला हृदयस्तोत्रमिदं भक्तिसमन्वितः पठेद्यो बगला तस्य प्रसन्ना पाठतो भवेत् पीतध्यानपरो भक्तो यः शृणोत्यविकल्पतः निष्कल्मषो भवेन्मर्त्यो मृतो मोक्षमवाप्नुयात् आश्विनस्य सिते पक्षे महाष्टयां दिवानिशं यस्त्विदं पठते प्रेम्णा बगला प्रीतिमेति सः देवालये पठन् मर्त्यो बगला ध्यायतीश्वरीं पीतवस्त्रावृतो यस्तु तस्य नश्यन्ति शस्त्रवः पीताचाररतो नित्यं पीतभूषां विचिन्तयन् बगलायाः पटे नित्यं हृदयरत्नोत्तमुत्तमं न किञ्चिद्दुर्लभं तस्य दृश्यते जगतीतले शत्रवो ग्लानिमायान्ति तस्य दर्शनमात्रतः इति सिद्धेश्वरतन्त्रे उत्तरकाण्डे श्रीबगलापटले श्रीबगलाहृदयस्तोत्रम्।